श्रीमन्नारायणीयं दशकं 80 सत्राजितस्त्वमतलुब्धवदक्तलब्धं दिव्यं स्यमन्तकमणिं भगवन् नयाची तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां चलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमणे नाल्पमनसा रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम् अहन्नेनं सिंहो मणिमहसि मांसप्रमवशात् कबीन्द्रस्तं हत्वा मणिमपि च भालाय तदिवान् शशंसु सत्राजीत् गिरमणुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भू कविगुहाम् भवन्तमवितर्कयन् नतिवया स्वयं जाम्बवान् मुकुन्दचरणं हिमां कैहरोदु मिथ्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं स्तव समर्चनं व्यधितभक्तचूडामणिः बुद्ध्वा ततेन दत्तां नवरमणीं वरमणीं च परिगृह्णन् अनुगृह्णन् अमुमाघा सपदि च सत्राजिते मणिं प्रादः तदनु सकलु व्रीडा लोला विलोल विलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यै वाधान् मणिं गहनाशयः व्रीडाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाहकतया त कुरून् प्रयाते हि कान्दिनेय कृतवर्मगिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार शोकात् कुरूणुपगतामवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्तां रत्ने सशङ्ग इव मैथिलगेहमेत्य रामो गतां समशिषि शितधार्धराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजितकुशरितस्य युयोज हिंसाम् अक्रूरतो मणिमणा हृतवान् पुनस्त्वं तस्यैव भूतिमुपधातु मिति ब्रुवन्ति भक्तस्त्वयि स्थिरतर सहिघान्तिनेय तस्यैव का पतमति कथमीश जाता विज्ञानवान् प्रशमवानहमित्युद्दीर्णं गर्वं द्रिवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तं आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुब्रदधरे विनिधाय तुष्यन् भामाकुचान्तरशयः पवनेशपाया श्रीहरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोटानिकरे भगवती अम्मये शरणं आनंद चिन्मयने शरणं नारायण अखिलगुरो भगवन्नमस्ते सर्वत्र गोविंद नाम संकीर्तनं गोविंदा गोविंदा।